भारत अमेरिकयोर् मध्ये अद्य वर्तते द्विपक्षीय वार्ताक्रमः रक्षा क्षेत्रे सहयोग संवर्धने स्यात् तत्र बलम् प्रधानमंत्री मोदी अमेरिका संसदम् अपि संबोध्यात् असौ ह्यः व्हाइट हाउस इत्यत्र तदीय राष्ट्रपतिम् अमिलत्। प्रधानमन्त्रिणः वाशिंगटन नगरे माइक्रोन टेक्नोलॉजी जनरल इलेक्ट्रिक एयरोस्पेस एप्लाइड मटेरियल्स इत्येतस्य प्रमुखाधिकारिभिः सह उपवेशनम् सीईओ गैरी ई डिकर्सन इत्यसौ भारतम् अकथयत् विश्वस्य अनेक देशानाम् एकं विश्वसनीयं मित्रम्। प्रधानमन्त्री मोदी भारतस्य उड्डयन नवीकरणीयोर्जा क्षेत्रे महद्भूमिकां निभालनाय आमन्त्रितवान्। प्रधानमंत्री नरेंद्र मोदी संयुक्त राज्य अमेरिकायाः फर्स्ट लेडी जिल बाइडेन इत्येषा च एनएसएस इत्यस्य यात्रां कृतवन्तौ। प्रधानमंत्री मोदी उक्तवान् यत् भारत अमेरिका मैत्री सतत समावेशी वैश्विक विकासाय भविष्यति। सहैव देशयोर् मध्ये शिक्षानुसंधानयोः पारस्परिक सहयोग वर्धापने अभिव्यक्ता इच्छा। गृहमंत्री अमित शाह मणिपुर स्थितौ चर्चायै शनिवासरे नवदेहल्याम् आह्वयत् एकं सर्वदलीयोपवेशनम्। केन्द्र प्रशासनम् राज्ये वर्तमान स्थितिषु दत्त दृष्टिमत् वर्तते। सैफ चैंपियनशिप स्पर्धायां भारतस्य दलनायकः सुनील क्षेत्रिणः भद्रतरं प्रदर्शनम्। तेन प्रदर्शनेन पाकिस्तानं 4-0 पराभूतम्। एशियायाः द्वितीयः सर्वश्रेष्ठः क्रीडकः असौ संसिद्धः। अभिवादये अयमहमस्मि तेजस् अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे। अथ इदानीं वार्ताः विशदय्य। भारतामेरिकयोर्मध्ये अद्य द्विपक्षीय वार्ताक्रमः वर्तते यत्र रक्षा क्षेत्रे सहयोग संवर्धने बलमपि स्यात्। प्रधानमंत्री मोदी अमेरिक कांग्रेस दलीय संयुक्त संसद सत्रमपि संबोध्यात्। प्रधानमंत्री मोदिनः वाशिंगटन नगरे राजकीय सम्मानेन सार्धं स्वागतं करिष्यते। बाइडेन तस्य च पत्नी जिल बाइडेन इत्यपि प्रधानमन्त्रिणः मोदिनः स्वागते रात्रिभोजस्य अपि आयोजनं कृतवन्तौ। अतः प्राक् प्रधानमंत्री नरेंद्र मोदी वाशिंगटन डीसी इत्यत्र अमेरिकम राष्ट्रपतिम जो बाइडेन इत्यमुम व्हाइट हाउस इत्यत्र मिलितवान्। संयुक्त राष्ट्र संघ मुख्यालये बुधवासरे विश्वस्य विभिन्न देशानां लोकैः भारतीय प्रधानमन्त्रिणा नरेंद्र मोदिना सह योगाभ्यासः विहितः। एतस्मिन् नवधौ प्राचीन भारतीय परम्परायाः वसुधैव कुटुम्बकम् इत्यस्य भावः दृष्टिंगतः। प्रधानमंत्री अत्रावसरे उक्तवान् यत् सर्वदेशीयानां लोकानां योगाचरणं सुखदम् अस्ति। प्रधानमंत्री नरेंद्र मोदी वाशिंगटन डीसी इत्यत्र अनेकैः प्रमुख कार्याधिकारिभिः सह पृथक् पृथक् उपवेशनानि कृतवान्। माइक्रोन टेक्नोलॉजी इत्यस्य मुख्य कार्याधिकारी संजय मेहरोत्रा उक्तवान् यत् प्रधानमन्त्रिणा सह उपवेशनं सम्यक् स्थितम्। असौ उक्तवान् यत् प्रधानमन्त्री मोदिनः दृष्टिकोणेन देशस्य च भूयमान प्रगत्या अतिप्रभावितः अस्मि। प्रधानमन्त्री भारते सेमीकंडक्टर इत्येतस्य निर्माणाय आमन्त्रितवान्। सेमीकंडक्टर इत्येतस्य निर्माण्याः एप्लाइड मटेरियल इत्येतस्य मुख्य कार्यकारिणा गैरी ई डिकर्सन इत्यमुना अपि प्रधानमन्त्री मिलितवान्। तत्र निवेश निर्माण विषये अपि असौ चर्चितवान्। तत्रैव जनरल इलेक्ट्रिक एयरोस्पेस इत्यस्य मुख्य कार्यकारी एच लॉरेंस कल्प इत्यसौ अपि प्रधानमन्त्रिणं मिलितवान्। भारतस्य उड्डयन नवीकरणीयोर्जा क्षेत्रे महद्भूमिकां निभालनाय प्रधानमन्त्री अमुम् आमन्त्रितवान् अपि। प्रधानमंत्री नरेंद्र मोदी अथ च संयुक्त राज्य अमेरिकायाः प्रथम महिला जिल बाइडेन इत्येषा वर्जीनिया नगरस्य अलेक्जेंड्रिया स्थाने राष्ट्रीय विज्ञान संस्थानं निरीक्षितवती। एताभ्यां संयुक्त राज्य अमेरिकायाः भारतस्य च छात्रैः सह मेलनं कृतं। ययोः उभयोः देशयोः अर्थव्यवस्था वर्धनाय प्रमुखोद्योगेषु सफलतापाप्तये कौशलं सम्पादयन्तः सन्ति। अत्रावसरे प्रधानमन्त्रिणा उक्तं यत् तदीय प्रशासनेन विद्यालयेषु प्रायः 10,000 अटल टिंकरिंग लैब इति प्रयोगशालाः स्थापिताः
यासु च बालेभ्यः विभिन्न नवाचारेभ्यः सर्वप्रकारिकाः सुविधाः प्रदीयन्ते। उपराष्ट्रपतिः जगदीप धनखड़ अद्य जम्मू यात्रां करिष्यति। तत्र जम्मू विश्वविद्यालयस्य विशेष दीक्षांत समारोहे मुख्यातिथिरूपेण असौ सम्मिलिष्यति। उपराष्ट्रपतिः एतदनन्तरं मातुः वैष्णोदेव्याः मन्दिरे दर्शनमपि करिष्यति। जम्मू स्थिते राजभवने तस्य कार्यक्रमो वर्तते अद्य। मणिपुरस्थितौ चर्चां कर्तुं गृहमंत्री अमित शाहः शनिवासरे नवदेहल्यां सर्वदलीयम् एकं उपवेशनं करिष्यति। गृहमंत्रालयस्य प्रवक्ता ट्वीट संदेशेन एषा सूचना प्रकाशिता। ट्वीट संदेशेन लिखितम् अस्ति यत् केन्द्रीय गृहमंत्री अमित शाहः मणिपुरस्थितौ चर्चां कर्तुं जून मासस्य चतुर्विंशे दिनांके मध्याह्ने त्रिवादने नवदेहल्याम् एकं सर्वदलीयम् उपवेशनम् आकारितवान् अस्ति। ध्यातव्यमस्ति यत् केन्द्रप्रशासनं सततं मणिपुरराज्यस्थितौ पश्यदस्ति। G20 शिक्षा कार्य समूहस्य चतुर्थम अंतिमं चोपवेशनम् ह्यः पुणे नगरे सफलतया सम्पन्नम्। EDWG इत्येतस्य अस्मिन् उपवेशने G20 समवाय सदस्य देशानां आमंत्रित देशानां अंतरराष्ट्रीय संघटनानां च प्रायः 80+ प्रतिनिधयः प्रतिभागित्वेन स्थिताः। एतत्काले एतत् प्रतिनिधिभिः EWG प्रतिवेदनं सारांशं च सज्जीकरण दिशि भारताध्यक्षतायां निरन्तरं विधीयमान प्रयासाः प्रशंसिताः। एतत् परिणाम जातम् एव समस्त शिक्षार्थिभ्यः समावेशिनीम् उच्च गुणवत्तायुक्तां च शिक्षां सुनिश्चेतुं समन्वित कार्यमार्गदर्शनं कुर्वद्भ्यः अन्ताराष्ट्रिय समुदायेभ्यः कल्पित रूपरेखायाः कार्यं करिष्यति। एतदुपवेशनं चत्वारि प्राथमिकतायुतानि क्षेत्राणि सबलं प्रतिपादितानि, यत्र विशेष रूपेण मिश्रित शिक्षा संदर्भे आधारभूत साक्षरतायाः संख्याज्ञानस्य च सुनिश्चयनं, प्रौद्योगिकी सक्षम शिक्षणस्य अधिकतया समावेशित्वेन विधानं, कार्यस्य भविष्य संदर्भे क्षमता निर्माणं, आजीवनञ्च शिक्षणस्य नवाचारस्य च संवर्धापनं सम्मिलितमस्ति। उपवेशने अध्यापनस्य शिक्षण दृष्टिकोणस्य च शिक्षाशास्त्रस्य च क्षमता निर्माणस्य बहुभाषावादस्य संदर्भे अपि शिक्षकाणां प्रशिक्षणं इत्याद्य विषयेषु विचार विमर्शो भवत्। G20 इति देशानां श्रम संबंधी समूहस्य शिखरोपवेशनमद्य बिहार राजधान्यां पटना नगर्याम् आरभ्यते। उपवेशने भारतं समेत्य 28 देशानां 73+100 प्रतिनिधयः सहभागं करिष्यन्ति। उपवेशने सार्वभौमिकी सामाजिक सुरक्षा अथ च महिलाः कार्य भविष्यञ्च प्रभृति विषयेषु व्यापक चर्चा भविष्यति। L20 इत्यस्य सम्मेलनस्य शुभारम्भं बिहारस्य राज्यपालः फागु चौहानः दीपं प्रज्वाल्य विधास्यति। एतस्मिन् हि उपवेशने केन्द्रीय श्रम मन्त्री भूपेन्द्र यादवः, केन्द्रीय श्रम राज्यमन्त्री रामेश्वर तेली अथ च बिहार प्रशासनस्य श्रम मन्त्री सुरेन्द्र रामः अपि उपस्थिताः भविष्यन्ति। अवधातव्यं यत् G20 इत्यस्मिन् समूहे विद्यमानान् देशान् अतिरिच्य भारतेन ऐषमः स्वीयायाम् ऐतिहासिकाध्यक्षतायां उपवेशनाय 8 अतिरिक्त देशाः आमंत्रिताः सन्ति। केन्द्रीय गृहमंत्री अमित शाह अद्य मध्य प्रदेशस्य बालाघाट स्थले रानी दुर्गावत्याः वीरतायाः बलिदानस्य च गाथां प्रतिजनं प्रापयितुं 6-दिवसीयायाः गौरवयात्रायाः आरम्भं करिष्यति। राज्य प्रशासनेन आरप्स्यमाना वीरांगना रानी दुर्गावती गौरवयात्रा बालाघाट छिंदवाड़ा सिंगरामपुर कालिंजर दुर्ग धौहनी प्रभृति स्थानेभ्यः आरभ्य शहडोल पर्यन्तं प्राप्स्यति। गृहमंत्री अमित शाह बालाघाट स्थले प्रचार यात्रायामपि सहभागं विधास्यति। अंतरराष्ट्रीय योग दिवसावसरे संयुक्त राष्ट्र मुख्यालये आयोजिते योग कार्यक्रमे संयुक्त राष्ट्रे भारतस्य स्थायी प्रतिनिधित्वेन विद्यमाना रुचिरा कम्बोजः उक्तवती यत् एतत् दिनम् ऐतिहासिकम् अस्ति, यतः अत्र प्रधानमन्त्रिणा नरेन्द्र मोदिना संयुक्त राष्ट्र परिसरे योग नेतृत्वं कृतम् अस्ति। अपि च कम्बोज वर्यया एकस्मिन् स्थले अधिकतम देशीयानां योग प्रतिभागिनां संख्यायै गिनीज विश्वकीर्तिमान वाप्तये अपि प्रसन्नता प्रकटिता। Today was very unique in that Prime Minister Modi led us in doing yoga at the United Nations. You would all recall that in December 2014, it was under the Prime Minister's leadership and guidance that 21st June was inscribed as International Yoga Day. And therefore today it was a matter of deep, deep honor for us and for the United Nations that the Prime Minister led us in doing yoga. And I'm also very happy to say that a record was also set. The maximum number of yoga participants in one place took place today at the United Nations. 191 countries had registered,
And well, the Guinness gave us this certificate, which signifies that the maximum number of countries participated at the Yoga Day held in the United Nations on 21st June 2023. रूस देशेन बुधवासरे यूक्रेन देशस्य एकस्मिन् नगरे मिसाइल इति प्रक्षेपणास्त्रेण आक्रमणं कृतम्। एतस्मिन् आक्रमणेन नागरिकद्वयं व्रणितं जातम्। घटनास्थले विद्यमानेन आरक्षिबलेन रोगिवाहकैश्च व्रणितौ चिकित्सालयं प्रापितौ। अथ क्रीडावार्तासु सेफ चैंपियनशिप इत्यस्यायां प्रतियोगितायां भारतीय पदकन्दुकदलेन विजयपुरस्सरं क्रीडारम्भो विहितः। भारत दलेन बेंगलुरु नगरे पाकिस्तान दलं चतुश्शून्यतः गोलकांकांतरालेन पराजितम्। अत्र स्पर्धायां भारतीयस्य दलनायकस्य सुनील क्षेत्रिणः भद्र प्रदर्शनम् अभवत्। एशियाया च द्वितीय सर्वश्रेष्ठः क्रीडकः असौ संसिद्धः। देहली राजधानी क्षेत्रे कतिपयेषु क्षेत्रेषु वृष्ट्या वातावरणं सुष्ठु संवृत्तम्। राजधान्यां देहल्यां नैकेषु स्थानेषु अद्य प्रातः विहित वृष्ट्या जनाः औष्ण्येन मुक्तिं प्राप्तवन्तः। एतद्वार्ता संस्करणम् इदानीं सम्पद्यते। अभिनवाभिर्वार्ताभिः सह पुनः उपस्थास्यामः। तावद् मङ्गलं भूयात्।